अथ श्री राधाकृष्णाष्टकस्तोत्रम्। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरता सुधा सिन्धुं दीनबन्धुं दयाकरं सौरिकुलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकं सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम्। अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदं सुभगं राधिका कृष्णं किशोरवरसंयुतम् असीमकरुणागारं नमामि जगदीश्वरं जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः। भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकं राधाकृष्णाष्टकं स्तोत्रं युग्माङ्घ्रिभक्तिसम्प्रदम्। राधा सर्वेश्वराद्येन शरणान्तेन निर्मितम्। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरता सुधा सिन्धुं दीनबन्धुं दयाकरं सौरिकुलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकं सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम्। अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदं सुभगं राधिका कृष्णं किशोरवरसंयुतम् असीमकरुणागारं नमामि जगदीश्वरं जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः। भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकं राधाकृष्णाष्टकं स्तोत्रं युग्माङ्घ्रिभक्तिसम्प्रदम्। राधा सर्वेश्वराद्येन शरणान्तेन निर्मितम्। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरता सुधा सिन्धुं दीनबन्धुं दयाकरं सौरिकुलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिका कृष्णं भक्तवाञ्छाप्रदायकं सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम्। अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदं। सुभगं राधिकाकृष्णं किशोरवरसंयुतम् असीमकरुणागारं नमामि जगदीश्वरम्। जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितम् मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः। भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकम्। राधाकृष्णाष्टकं स्तोत्रं युग्माङ्घ्रिभक्तिसम्प्रदम् राधा सर्वेश्वराद्येन शरणान्तेन निर्मितम्। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरता सुधा सिन्धुं दीनबन्धुं दयाकरम्। सौरिकुलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिकाकृष्णं भक्तवाञ्छाप्रदायकम्। सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम्। अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः। राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदम्। सुभगं राधिकाकृष्णं किशोरवरसंयुतम् असीमकरुणागारं नमामि जगदीश्वरम्। जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः। भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकम्। राधाकृष्णाष्टकं स्तोत्रं युग्माङ्घ्रिभक्तिसम्प्रदम् राधा सर्वेश्वराद्येन शरणान्तेन निर्मितम्। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरता सुधा सिन्धुं दीनबन्धुं दयाकरम्। सौरिकुलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिकाकृष्णं भक्तवाञ्छाप्रदायकम्। सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम्। अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः। राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदम्। सुभगं राधिकाकृष्णं किशोरवरसंयुतम् असीमकरुणागारं नमामि जगदीश्वरम्। जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः। भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकम्। राधाकृष्णाष्टकं स्तोत्रं युग्माङ्घ्रिभक्तिसम्प्रदम् राधा सर्वेश्वराद्येन शरणान्तेन निर्मितम्। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरता सुधा सिन्धुं दीनबन्धुं दयाकरम्। सौरिकुलसुकुञ्जेषु विहरन्तं हृदा भजे। वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिकाकृष्णं भक्तवाञ्छाप्रदायकम् सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम्। अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदम्। सुभगं राधिकाकृष्णं किशोरवरसंयुतम् असीमकरुणागारं नमामि जगदीश्वरम्। जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः। भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकम्। राधाकृष्णाष्टकं स्तोत्रं युग्माङ्घ्रिभक्तिसम्प्रदम्। राधा सर्वेश्वराद्येन शरणान्तेन निर्मितम्। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरता सुधा सिन्धुं दीनबन्धुं दयाकरम्। सौरिकुलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिकाकृष्णं भक्तवाञ्छाप्रदायकम्। सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम्। अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदम्। सुभगं राधिकाकृष्णं किशोरवरसंयुतम् असीमकरुणागारं नमामि जगदीश्वरम्। जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः। भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकम्। राधाकृष्णाष्टकं स्तोत्रं युग्माङ्घ्रिभक्तिसम्प्रदम्। राधा सर्वेश्वराद्येन शरणान्तेन निर्मितम्। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणं मधुरता सुधा सिन्धुं दीनबन्धुं दयाकरम्। सौरिकुलसुकुञ्जेषु विहरन्तं हृदा भजे वकुलकदलीकुञ्जे राधाकृष्णविराजितं सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितं स्मरामि राधिकाकृष्णं भक्तवाञ्छाप्रदायकम्। सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम्। अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपं श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदम्। सुभगं राधिकाकृष्णं किशोरवरसंयुतम् असीमकरुणागारं नमामि जगदीश्वरम्। जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः। भक्तैश्च भावनालभ्यं। गुणज्ञैः परिकीर्तितम्। राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकम्। राधाकृष्णाष्टकं स्तोत्रं युग्माङ्घ्रिभक्तिसम्प्रदम्। राधा सर्वेश्वराद्येन शरणान्तेन निर्मितम्। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणम्। मधुरता सुधा सिन्धुं दीनबन्धुं दयाकरम्। सौरिकुलसुकुञ्जेषु विहरन्तं हृदा भजे। वकुलकदलीकुञ्जे राधाकृष्णविराजितम्। सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितम्। स्मरामि राधिकाकृष्णं भक्तवाञ्छाप्रदायकम्। सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम्। अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपम्। श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः। राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदम्। सुभगं राधिकाकृष्णं किशोरवरसंयुतम्। असीमकरुणागारं नमामि जगदीश्वरम्। जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितम्। मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः। भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितम्। राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकम्। राधाकृष्णाष्टकं स्तोत्रं युग्माङ्घ्रिभक्तिसम्प्रदम्। राधा सर्वेश्वराद्येन शरणान्तेन निर्मितम्। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणम्। मधुरता सुधा सिन्धुं दीनबन्धुं दयाकरम्। सौरिकुलसुकुञ्जेषु विहरन्तं हृदा भजे। वकुलकदलीकुञ्जे राधाकृष्णविराजितम्। सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितम्। स्मरामि राधिकाकृष्णं भक्तवाञ्छाप्रदायकम्। सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम्। अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपम्। श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः। राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदम्। सुभगं राधिकाकृष्णं किशोरवरसंयुतम्। असीमकरुणागारं नमामि जगदीश्वरम्। जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितम्। मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः। भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितम्। राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकम्। राधाकृष्णाष्टकं स्तोत्रं युग्माङ्घ्रिभक्तिसम्प्रदम्। राधा सर्वेश्वराद्येन शरणान्तेन निर्मितम्। राधाकृष्णं सदा वन्दे वृन्दावनविहारिणम्। मधुरता सुधा सिन्धुं दीनबन्धुं दयाकरम्। सौरिकुलसुकुञ्जेषु विहरन्तं हृदा भजे। वकुलकदलीकुञ्जे राधाकृष्णविराजितम्। सखीवृन्दैर्मुदाराध्यं पुष्पमाला सुशोभितम्। स्मरामि राधिकाकृष्णं भक्तवाञ्छाप्रदायकम्। सुरवृन्दैः सदा सेव्यं राधाकृष्णं नमाम्यहम्। अनन्यरसिकैर्ध्येयं जगद्बीजं व्रजाधिपम् श्रुतिमन्त्रैः समाराध्यं गीयमानं सुधीजनैः राधाकृष्णं प्रभाते च प्रणमामि कृपास्पदम् सुभगं राधिकाकृष्णं किशोरवरसंयुतम् असीमकरुणागारं नमामि जगदीश्वरम् जम्बूरसालकुञ्जेषु राधाकृष्णसुशोभितं मुनीन्द्रादिगिरागीतं प्रणमामि पुनः पुनः भक्तैश्च भावनालभ्यं गुणज्ञैः परिकीर्तितं राधाकृष्णं रसाधारं वन्दे प्रणतिपूर्वकम् राधाकृष्णाष्टकं स्तोत्रं युग्माङ्घ्रिभक्तिसम्प्रदम् राधा सर्वेश्वराद्येन शरणान्तेन निर्मितम्।